ఓం శ్రీ గురుభ్యో నమః. హరిః ఓం. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. గురుర్బ్రహ్మా గురుర్విష్ణుః గురుర్దేవో మహేశ్వరः. గురుः సాక్షాత్ పరం బ్రహ్మ తస్మై శ్రీ గురవే నమః. సరస్వతీ నమస్తుభ్యం వరదే కామరూపిణి విద్యారంభం కరిష్యామి సిద్ధిర్భవతు మే సదా. ధ్యానం పీతాంబరం करविराजितशङ्खचक्र कौमोदकी सरसिजम् करुणासमुद्रम् राधासहायमतिसुन्दरमन्दहासम् पातालयेशमनिशं हृदे भावयामि. ॐ श्रीगुरुभ्यो नमः. ॐ नमो भगवते वासुदेवाय. ॐ श्रीकृष्णाय परब्रह्मणे नमः. अथ श्रीमन्नारायणीयं प्रथमं दशकं श्रीभगवन्महिमानुवर्णनम् सान्द्रानन्दावबोधात्मकमनुभमिदं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यञ्जनानाम् एवं दुर्लभ्य वस्तुन्यभिसुलभतया हस्तलब्धे यदन्यत् तन्वा वाचाधिया वा भजति पथ जनः क्षुद्रदैव स्फुटेयम् एते तावत् वयं तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः सत्त्वय्यत्तत्पराभ्यामपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम् तत्स्वच्छत्वाद्यदच्छादित परसुखचिद्गर्भनिर्भासरूपम् तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्तावलि सुभगतमे निर्मल ब्रह्मसिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्तं सकल इति वचस्तत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमजभजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पाधिकाले तस्या संशुद्धमं शङ्खमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा दधासि स्वमहिमविभवा कुण्ठवैकुण्ठरूपं तत्ते प्रत्यग्रधाराधर ललितकलायावळि केलिकारं लावण्यस्यैकसारं सुकृतिजनदुषां पूर्णपुण्यावतारम् लक्ष्मीनिःशङ्खलीला निलयनममृतस्यन्दसन्दोहमन्तः सिञ्चत् सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ कष्टाते सृष्टिज्येष्ठा बहुतर भवखेदावहा जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मध्याभिजाने नो चेज्जीवाः कथौ वा मधुरतरमिदं त्वत्वपुश्छिद्रसार्द्रं नेत्रैः श्रोत्रैश्च पीत्वा परमरसा सुधाम्भोधिपूरे रमेरन्
नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानप्यर्थान् कामानजस्रं वितरति परमानन्दसान्द्रां गतिं च निःशेषलभ्यो निरवधिकफलपारिजातो हरे त्वं क्षुद्रन्तं शक्रवाणी द्रुममपि लशति व्यर्थमतिव्रजोऽयम् कारुण्यात् काममन्यन् ददति खलु परे स्वात्मदस्त्वविशेषात् ऐश्वर्यादीशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वं त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्फीतभाग्याः त्वञ्चात्मा रामये वेद्यतुलगुणगणाधार शौरे नमस्ते ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां तेजःसंहारि वीर्यां विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गाः सङ्गाः सदा श्रीरखिल विदसि न क्वापि ते सङ्गवार्ता तद्वादागारवासिं मुरहर भगवच्छब्द मुख्याश्रयोऽसि इति श्रीमन्नारायणीये श्रीभगवन्महिमानुवर्णनं नाम प्रथमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं द्वितीयं दशकं श्रीभगवद्रूपवर्णनम् सूर्यस्पर्धिकिरीटमूर्ध्वतिलकप्रोद्भासि पालान्तरम् कारुण्याकुलनेत्रमार्दहसितोल्लासं सुनासापुटम् घण्टोत्यन्मकराभकुण्डलयुगघण्टोज्ज्वलत्कौस्तुभम् तत्रूपवनमाल्यहारपटलश्रीवत्सदीप्रं भजे येयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्गितः श्रीमद्बाहुचतुष्कसङ्गदगदा शङ्खारि पङ्केरुहाम् काञ्चित् काञ्चन काञ्चिलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्त्यन्तवार्तिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तन् कान्तिनिधानुतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं तद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवने कस्य कुतुकम् न कस्य कुतुकम् पुष्णादिविष्णो विभो तत्तां धृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरन्नास्ते स्वभक्तेष्वपि तेनास्यापत कष्टमच्युत विभो तद्रूपमानोज्ञकः प्रेमस्थैर्यमयाद चापलबला चापल्यवार्तोदभूत् लक्ष्मीस्तावकरामणीयकहृदैवेयं परेष्वस्तिरेत् यस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते एतद्ध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरा एवं भूतमनुज्ञतानवसुधा निश्यन्तसन्दोहनम् तद्रूपं परचिद्रसायनमयं चोर्चेदोहरं शृण्वताम् सद्य प्रेरयते मतिं मदयते रोमाञ्चयन्यङ्ककम् यासिञ्चत्यपि शीतबाष्पविसरैरानन्दमूर्च्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्मज्ञानमयात् भृशोत्तमतरो
योगीश्वरैर्गीयते सौन्दर्यैकरर सात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निःश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभ निष्कामं नियतस्वधर्मचरणं यत्कर्मयोगाभिधम् तत्रू तद्धूरेत्यफलै यदोपनिषदज्ञानोपलभ्यं पुनः तत्तव्यक्ततया सुदुर्गमतरं चित्तस्य तस्मात् विभो तत्प्रेमात्मकभक्तिरेव सततं स्वाधीयसि श्रेयसि अप्यायासकराणि कर्मपटलानि आचर्य निर्यन्मलाः बोधे भक्तिपते तवाप्युचिततामायान्ति किं तावता दृष्ट्वा तर्कपथे परन्तव वपुर्ब्रह्माख्यमन्ये पुनः चित्राद्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः तद्भक्तिस्तु कथारसं स्वामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीमक्लेशतस्तन्वती सद्यः सिद्ध्यकरी जयत्यै विभो सैवास्तु ते सैवास्तु मे त्वत्पदप्रेम प्रौढिरसार्द्र धृततरं वातालयाधीश्वर इति श्रीमन्नारायणीये श्रीभगवद्रूपवर्णनं नाम द्वितीयं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं तृतीयं दशकं भक्तस्वरूपवर्णनं भक्तिप्रार्थनाच्च पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो स्वरूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममुम् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् कदक्लिष्टं कष्टं तव चरणसेवारसपरेऽप्यनासक्तं चित्तं भवति बत विष्णो गुरुदयां भवत्पादाम्भोजस्मरणरसिको नाम निवहान् अहं गायं कुहचन विवक्ष्यामि विजने कृपाते जाता चेत् किमिव न हि लभ्यन्तनुभृताम् मदीयक्लेशौकप्रशमनदशा नाम कियती न के लोकेऽस्मिन्ननिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ता सुखगते स्मसक्ता विदधते मुनिप्रौढारूढा जगति खलु गूढात्मगतयः भवत्पादाम्भोजस्मरणविरुजो नारदमुखाः चरन्ति शस्वैरं सततपरिनिर्भातपरचित् तदानन्दाद्वैतप्रसर परमज्ञा किमपरम् भवद्भक्तिस्पीता भवतु मम सैवा प्रशमयेत् नैव प्रशमयेत् अशेषक्लेशौघन्न खलु हृदि सन्देहकणिका यथेद्व्यासस्योक्तिस्तव च वचनं नैगमवचः भवेन्मिथ्यारत्या पुरुषवचनप्रायमखिलं भवद्भक्तिस्तावत् प्रमुखमधुरा तद्गुणरसा किमप्यारूढा चेदखिल परिताप प्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधो दयमिलन् महानन्दाद्वैतं दिशति किमथ प्रार्थ्यमपरम् विधूय क्लेशान्ते कुरुचरणयुग्मं द्रुतरसं
भवत्क्षेत्रप्राप्तौ खरमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमत ते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रबुधाधिव्याधिप्रसवचलितेन्मामकहृदि त्वदीयन्तद्रूपं परमसुख चिद्रूपमुदीयात् उदञ्चद्रोमाञ्चो गलितबहुहर्षाश्रु निवहः यथा विस्मर्यासं दुरुपशमपीडापरिभवान् मरुद्गेहादीशत्वयि खलु परञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मां भूद् वरद गदभारं प्रशमयन् भवद्भक्तोत्तं झटिति कुरु मां कंसदमन किमुक्तै भूयोभिस्तव हि करुणा यावदुदीयात् अहं तावद्देव प्रहितविविधार्थप्रलपितः पुरक्लृप्ते वा पादे वरद तव नेष्यामि दिवसान् यदा शक्तिव्यक्तं नतिनुति निषेवा विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं भक्तिप्रार्थना चेति तृतीयं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते